श्री श्रीशिवानन्दलहरी ध्यानश्लोकम् ऐं कारह्रींकाररहस्ययुक्त श्रींकारगूडार्थमहाविभूत्या ॐकारमर्मप्रतिपादिनिभ्यां नमो नमः श्रीगुरुपादुकाभ्यां कलाभ्याम् चूडालङ्कृतशिकलाभ्यां निजतपःफलाभ्यां भक्तेषु प्रकटितफलाभ्यां भवतु मे शिवाभ्यां अस्तु गत्रिभुवनशिवाभ्यां हृदि पुनर्पवाभ्याम् आनन्दस्फुरतनुभवाभ्याम् नदीरियं गलन्ती शम्भूत्वच् चरितसरितकिल्बिशरजः दलन्तीति कुल्या सरनिषु पतन्ती विजयता दिशन्ती संसार भ्रमणपरितापोपशमनम् वसन्ति मच्चेदो ह्रदपुवि शिवानन्दलहरी वेद्यं हृद्यं त्रिपुरहरमाद्यं त्रिनयनं जडाभारोदारं चलतुरगहारं मृगधरं महादेवं देवं मयि सतय भावं पशुपतिं चिदालम्बं साम्बं शिवमदिविडम्बं हृदि भजे सहस्रं वर्तन्ते जगति विबुधा सूत्रफलताः न मन्ये स्वप्ने वा तदनुसरणं तत्कृतफलम् अरिब्रह्मादीनाम् अपि निकटपाजामशुलभं चिरं याचि शम्भो शिव तव पदाम्भुजभजनं स्मृतौ शास्त्रे वैद्ये शकुणकविताकाणभणिदौ पुराणे मन्त्री वा स्तुतिनटनहासिष्वचतुरः कथं राज्ञां प्रीतिः भवति मयुगोऽहं पशुपते। पशु मां सर्वज्ञ प्रतितकृपया पालय विभो कटो वा मृत्पिण्डोऽपि आनुरपि च धूमोऽग्निरचलः पटो वा तन्दुर्वा परिहरति किं वृताकण्डक्षोभं वहसि तरसा तर्गवचसा पदाम्भुजं शम्भोः भज परमसौख्यं व्रजसुधीः मनस्ते पादाब्जे निवसतु वचस्तोत्र करौ चाभिर्चायां श्रुतिरपि कथा कर्णनविधौ तव ध्यानि बुद्धिः नयनयुगलं मूर्तिर्विभवे परक्रन्तान् कैर्वा परमशिव जाने परमदः यथा रजतमिति काशास्मणिमणिः जले पैष्ठे क्षीरं भवति मृगतृष्णासु सलिलं तता भजति भवदन्यं जटजनः महादेवेशं त्वाम् मनसि च न मत्वा पशुपते कभीरे कासारी विशति बीजने घोरविपिने विशाले शैले च भ्रमति कुसुमार्तं जडमतिः समर्प्यैकं चेतः सरसिजमुमानाथ भवति सुखेनावस्तादुं जनैह न जानाति किमहो नरत्वं देवत्वं नगवनमृगत्वं नगवनमृगत्वमशकदा पशुत्वं गीडत्वम् भवतु विहगत्वादिजननं गत्वादिजननं सदा त्वत्पादाब्जस्मरणपरमानन्दलहरी विहारासत्तं चेत् किं वपुषा वटुर्वागीही वा यदिरपि जडीवा तदितरः नरो वा यस्कश्चिद् भवतु पव किं ते भवति यदीयं हृत्पद्मं यदि भवत दीनं पशुपते तदीयस्त्वं शम्भो भवसी पवभारम च वहसी गुहायां गेहिवा बहिर पिवने वा त्रिशिकरे जले वा वन्हौ वा वसतु वसते किं वद फलम् सदा यस्यैवान्तः करणमपि शम्भोतव पदे स्थितं चेत्योगोऽसौ स च परमयोगी स च सुखी असारे संसारे निजभजनदूरे जटदिया भ्रमन्तं मामन्धं परमकृपया पादुमुचितं मदन्यको दीनः तव कृपणरक्षादिनिपुनः त्रिगजति शरण्यः पशुपते प्रभुस् त्वं दीनानां खलु परमबन्धुः पशुपते प्रमुद्योऽहं तेषाम् अपि किमुद बन्धुत्वमनयोः त्वयैव क्षन्तव्याः शिवमदपराताश्च सकलाः प्रयत्ना कर्तव्य मदवनमीय बंधुशरणि उपेक्षा चेत न हरसी भव्यान विमुख दुराशा यदि भवा शिरस्त्वयि धात्रं न खलु सुवृत्तं पशुपते गतं वा निर्यत्नं करणकमुखेनैव विरुञ्जिर्दीर्घायुः भवतु भवता तत्परशिरः सतुष्कं संरक्ष्यम् स भुवि दैन्यं लिखितवान् विचारको वा मां विशदकृपयापादि शिव कडाक्षव्याबारः स्वयमपि च पलाद्वा पुण्यानां मयि करुणया वा त्वयि विभो प्रसन्नेऽपि स्वामिन् भवतमलपादाब्जयुकलं कथं पश्येयं मां स्थगयति नमः निलिम्बानां श्रेणिः निजकणकमाणिक्यमकुडैः त्वमेको लोकानां परमफलदो दिव्यपदवी वहन्तस्त्वन्मूलां पुनरपि भजन्ते हरिमुखाः कियद्वादाक्षिण्यं तव शिवमदाशा चकियती कथा वामद्रक्षां वहसि करुणा पुरीदृशा दुराशा भूयिष्ठे तुरतिपकृहत्वारघटके दुरन्ते संसारे तुरिदनिलये दुःखजनके मदायासं किं न व्यपनयसि कस्योपकृतये वदेयं प्रीतिश्चेत् तव शिवकृतार्ता खलु वयं सदा चरति युवतीनां कुचकिरौ नढत्याशाकाशो अति जडिति स्वैरमपितः कपालिन् भिक्षोमि हृदयकपि मद्यन्तचपलम् दृढं भक्त्या बत्वा शिव भवत दीनं कुरु विभो धृतिस्थम्भाधारा दृढगुणनिबद्धां सगमनां विचित्रां पद्भाड्या प्रतिदिवससन्मार्गकडितां स्मरारीमच्चितः स्फुटपटकुटीं प्राप्य विशदाम् जयस्वामिन् चित्य सह शिवगणैः सेवितविभो प्रलोभात्यैरुताहरणपरतन्तोदनिगृहे प्रवेशोत्युक्तः सन् भ्रमति बहुदातस्करपदे इमं चेतश्चोरम् कतमिह सहे शङ्कर विभो तवाधीनं कृत्वा मयि निरभराधे गुरुकृपां करोमि त्वत्पूजां सुखतो सुखतोमि भव विभो विदित्वं विष्णुत्वं दिशसि खलु तस्याः फलमिति पुनश्च त्वां द्रष्टुं दिविभुवि वहन् अदृष्ट्वा तत्कीतं कथमिह स हि कैलासे कणकमणिसौदेसहगणैः वसन् शम्भोरग्रेस्फुटकडितमूर्ताञ्जलिपुटः विभूषाम्बस्वामिन् परमशिव पाहीति निकतन् विधा दॄणां कल्पान् शनमिव विनेष्यामि सुखतः स वैर्ब्रह्मादीनां जय जय वचोभिर्नियमिनां गणानां केलिभिः मदकलमहोक्षस्य कगुदी स्थितं नीलग्रीवम् त्रिनयनमुमाश्लिष्टवपुषं कदा त्वां पश्येयं करतमृदतं मृकं कण्डपरशुं कदा वा त्वां दृष्ट्वा गिरिशतव भव्याङ्ग्रियुगलं गृहीत्वा हस्ताभ्याम् शिरसि नयने वक्षसि वहन् समाश्लिष्ट्याग्राह्य स्फुटजलजगन्धान् परिमलान् अलभ्यां ब्रह्मात्यैः मुदमनुभविष्यामि हृदये करस्तेः माद्रौ गिरिशनिकटस्थ तिधनपदौ गृहस्ति स्वर्पूजा मरशुरविचिन्तामणिगणे शिरस्ते शीतांसौ चरणयुकलस्ते किल शुभे कमर्तं तास्येहं भवतु भवदर्तं मम मनः सारू्यं तव पूजनी शिवमहा देवेति सङ्कीर्तने सामीभ्यं शिवभक्तितुर्यजनता साङ्कस्त्यसम्भाषणे सालोक्यं चचराचरात्मगदनु ध्याने भवानी पते युज्यं मम सिद्धमत्र भवति स्वामिन्कृतार्थोऽस्म्यहं त्वत्पादाम्बुजमर्चयामि परमं त्वां चिन्तयाम्यन्वहं त्वामीशं शरणं व्रजामि वचसा त्वामेव याचे विभू वीक्षामि दिशसाक्षुषीं सकरुणां दिव्यैश्चिरं प्रार्थितां शम्भो लोगकुरु मदीयमनसः सौख्योपदेशं कुरु वस्त्रो विदौ सहस्रकरता पुष्पार्चनी विष्णुता गन्धे गन्धवहात्मता न पचने बर्हिर्मुखा त्यक्षता पान्त्रिकाञ्चनगर्भदास्ति मयि चेद् पालेन्दुचूडामणे शुश्रूषां करवाणीति पशुपति स्वामिन् त्रिलोकी कुरु नालं वा परमोपकारकमिदं द्विकं पशूनां पति पश्यन् चराचरगणान् बाह्यस्थितान् रक्षितुं सर्वामर्त्यपलायनौशतमती ज्वालाकरम्भीकरम् निक्षिप्तं करलं गलीनकिलितं नोत्कीर्णमेव त्वया ज्वालूग्रस्सकलामराधिभयतः श्वेलकृतं वा त्वया दृष्ट किं च किं जिह्वायां निहितश्च सिद्धकुटिका वा कण्डदिशीपृतः किं ते नीलमणिर्विभूषणमयं शम्भो महात्मन्वद नालं वा सकृदेव देव भवतः सेवानदिर्वानुदिः पूजा वा स्मरणं कदा श्रवणमपि आलोकनं मादृशा स्वामिन्न आयासेन किं लभ्यते का वा भवति चेत् किं प्रार्थनीयं तदा किं ब्रूमस्तव साहसं पशुपते कस्यास्ति शम्भो भवत् धैर्यं चेतृशमात्मनस्तिरियं सा नेखतं लभ्यते पश्यत्येव गणं नश्यत्प्रपञ्चं लयं पश्यन्निर्पय एक एव विहरत आनन्दशान्तो भवान् योगक्षे मधुरन्तरस्य सकल श्रेयःप्रदोद्योगिनो दृष्टादृष्टमदुपदेशकृतिनो बाह्यान्ध्रविव्यापिनः सर्वज्ञस्य दयाकरस्य भवतः किं वेदितव्यं मया शम्भो त्वं परमान्तरङ्ग मे सिद्धे स्मराण्यं वहन् भक्तो भक्तिगुणावृत्तिमुदमृत आपूर्णे प्रसन्ने मनः कुम्भे साम्बतवाग्रिपल्लवयुगं संस्थाप्य संवित्फलं सत्वं मन्त्रमुदीरयन्निजशरी आखरशुद्धिं वहन् पुण्याहं प्रकटीकरोमि रुचिरम् कल्याणमापादयन् आम्नायाबुदिमातरीण सुमनः सङ्गासमुद्यन्मनः मन्तानं तृडभक्तिरज्जुसहितं कृत्वा मतित्वा ततः सोमं कल्पतरुं सुपर्वसुरभिं चिन्तामणिं धीमतां नित्यानन्दसुधां निरन्तररमा सौभाग्यमादन्वते। प्राक्पुण्याचलमार्गदर्शितसुधा मूर्तिः प्रसन्न शिवः मृगतर पूर्णस्तमोमोचकः चेतः पुष्करलक्षितो भवति चेत् आनन्दपातो निधिः प्राकल्पेन विजृम्भते सुमनसां वृत्तिस्तदा जायते धर्मो मे सुचरितः पापं विनाशं गतं कामक्रोधमदादयो विगलिताः कालाशुकाविष्कृताः ज्ञानानन्दमहौषधिः सुफलिता सदा मान्ये मानसपुण्डरीकनकरे राजावदंसे स्थिते दीयन्त्रेणवचोकटेन कविता कुल्योपकुल्याक्रमैः आनीतैश्च सदा शिवस्य चरित अम्बोराशि दिव्यामृदैः हृत्केदारयुदाश्च भक्ता कलमा साफल्यमादन्वती दुर्भिक्षान् मम सेवकस्य भगवन् विश्वे शपीदि कुतः पापोत्पादविमोचनाय रुचिः ऐश्वर्याय मृत्युज्जय स्तोत्रत्याननति प्रदक्षिणसपर्या आलोकनाकर्णने जिह्वाचित्तशिरो गृहस्तनयन श्रोत्रैरहं प्रार्थितः मामाज्ञापय तन्निरूपयमुहुः मामेव मामेवचह। च म्भीर्यं परिखापदं गणतृदिः प्राकारविद्यद्गुण स्तोमश्चाप्तपलं गणेन्द्रियचयः द्वाराणि ते स्थितः विद्यावस्तुसमृद्धिरित्य किल सदा दुर्गादिप्रियदेव मामगमनो दुर्गे निवासं कुरु मा गच्छमितस्तदो गिरिशभो मय्येव वासं कुरु स्वामिन्नादिगिराद मामगमनः गान्धारसीमातरे वर्तन्ते बहुशो मृगामदजुष मात्सर्यमोहादयः स्थान्हत्वा मृगया विनोदरुचिता लाभं च सम्प्राप्स्यसि करलग्नमृगकरीन्द्रभङ्गः घनशार्दूलविकण्डनौस्तजन्दुः गिरिशो विशदाकृतिश्च चेतः गुहरे पञ्चमुखोऽस्ति मे कुतो भीः चन्दशाकिशिकादिजवरीः संसेविते शाश्वते सौख्यापादिनिकेतवेदिनि सुदा हारैः फलैर्दीपिते चेतः पक्षिषिकामणि त्यजवृता सञ्चारमन्यैरलं नित्यं शङ्करपादपद्मयुगली नीडेविहारं कुरु आकीर्णीनक राजी गांधी विभवी उद्यत्सुदा वैभवी आदौ ती पिच पद्मराग ललिते हम सब राश्रिते नित्यं भक्ति वधू गणेशरहसी स्वेच्छा विहारं कुरु स्ति मानसराजहंसगिरिजा नाताङ्ग्रिसौदान्तरे शम्बुद्यानवसन्तसङ्गिनिहृद् आरामि गजीर्णच्छदाः स्रस्ता भक्तिलता चडाविलसिताः पुण्यप्रवालश्रिताः दीप्यन्ते गुणकोरगाजपवचः पुष्पाणि सत्त्वासना ज्ञानानन्दसुदामरन्दलहरी संवित्फलाप्युन्नतिः नित्यानन्दरसाल्यं सुरमुनी स्वादाम्बुजाताश्रयम् स्वच्छं सत्विजसेवितं सीवितं कलुष हृत् सत्त्वासनाविष्कृतं शम्बुध्यानसरोवरं व्रजमनो हंसवदं सस्थिरं किं शूत्राश्रयपल्लवभ्रमण सञ्जातश्रमं प्राप्स्यसि आनन्दा मृगपूरिता हरपदां भोजलबालोत्यदा स्थैर्यो भक्नमुदीत्य भक्तिलतिका शाकोपशाकान्विता उच्चैर्मानसकायमानपटलीम् आक्रम्य निष्कल्मषा नित्याभीष्टबलप् प्रदात मे सत्कर्म संवर्धिता संध्यारंभ विजृंबित श्रुतिशिस्थरा संप्रेम प्रमरा भीम सकत् भोगीन्द्राभरणं समस्तसुमनः पूज्यं गुणाविष्कृतं सेवे श्रीगिरिमल्लिकार्जुनमहालिङ्गं शिवालिङ्गितम्